उत्पादकं यत् प्रवदन्ति उत्पादकं यत् प्रवदन्ति बुद्धेः अधिष्ठितं सत्पुरुषेण सांख्याः व्यक्तस्य कृत्स्नस्य तदेकबीजम् व्यक्तस्य कृत्स्नस्य तदेकबीजम् अव्यक्तमीशं गणितं च वन्दे अव्यक्तं ईशं गणितं च वन्दे गणकभणितिरम्यं गणकभणितिरम्यं बाललीलावगम्यं बाललीलावगम्यं सकलगणितसारं सोपपत्तिप्रकारम् इति बहुगुणयुक्तं सर्वदोषैर्विमुक्तं पठ पठमतिवृद्ध्यै पठ पठमतिवृद्ध्यै लघ्विदं प्रौढिसिद्ध्यै लघु इदं प्रौढिसिद्ध्यै सीतया श्रूयतां प्रौढिः सीतया श्रूयतां प्रौढिः भास्करस्य गिरोरथ गायता धन्यतां मन्ये भास्करस्य गिरोधुना धन्यवादाः।